दशमस्कन्धः अथ त्रयस्त्रिंशोऽध्यायः 33rd chapter. श्रीशुक उवाच इत्थं भगवतो गोप्यः वाचस्सुपेशलाः जहुर्विरहजं तापम् तदङ्गोपचिताशिषः प्रारभत गोविन्दो रत्नैरन्वितः प्रीतैः अन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपी मण्डलमण्डितः योगेश्वरेण कृष्णेन सा मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानाम् कण्ठे स्वनिकटं स्त्रियः मन्येरन्नभस्तावद् विमानशतसङ्कुलम् लोकसां सदाराणाम् औत्सुक्यापहृतात्मना ततो दुन्दुभयो नेदुः पुष्पवृष्टयः रघुर्गन्धर्वपतयः स्त्रीकास्तत्यशोमलम् वलयानानुपुराणा किङ्किणीनां च योषिता प्रियाणाम् अभूच्छब्दः मूलोरासमण्डले
तत्रातिशुशुभेताभिः भगवान् देवकी सुतः मध्ये मणीनां हैमानां महामरकतो यथा पादन्यासैर्भुजविधुतिभिः स्मितैर्भुविलासैः मध्यन्मध्यैश्चलकुचपटैः कुण्डलैर्गण्डलोलैः जन्मुख्यकबररशना ग्रन्थय कृष्णवद्धो गायन्त्यस्तं तडित इव ताम् मेघचक्रे विरेजुः उच्चैर्जगुर्नृत्यमाना रक्तकण्ठ्योरतिप्रियाः कृष्णाभिमर्शमुदिता गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातिरमिश्रिताः निन्ये पूजिता तेन प्रियता साधु साध्विति तदेव ध्रुवमुन्निन्ये तस्यैमानं च बह्वदात् काचिद्रास परिश्रान्ता पार्श्वस्थस्य गदावृतः जग्राह बाहुना स्कन्धम् श्लतद्वलय मल्लिका त्रैकांसगतं बाहुम्
तत्रैकां जगतं बाहुं तत्रैकां जगतं बाहुं कृष्णस्योत्पलसौरभम् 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 चन्दनालिप्तमाघ्राय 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 हृष्टरोमाचुचुम्बः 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 तत्रैकां जगतं बाहुं कृष्णस्योत्पलसौरभम् चन्दनालिप्तमाघ्राय हृष्टरोमाचुचुम्बः तस्याश्चिन्नाट्यविक्षिप्त तस्याश्चिन्नाट्यविक्षिप्ता तस्याश्चिन्नाट्यविक्षिप्ता कुण्डलद्विषमण्डितम् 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 गण्डं गण्डे सन्दधत्या गण्डं गण्डे सन्दधत्या गण्डं गण्डे सन्दधत्या अदात्ताम्बूलचर्वितम् ताम्बूलचर्वितम् अदात्ताम्बूलचर्वितम् तस्याश्चिन्नाट्यविक्षिप्ता कुण्डलद्विषमण्डितम् गण्डं गण्डे सन्दधत्या अदात्ताम्बूलचर्वितम् नृत्यन्ती गायती काचित् नृत्यन्ते गायति काचित् नृत्यन्ते गायति काचित् पूजन्नूपुरमेखला पूजन्नोपुरमेखला पूजन्नोपुरमेखला पार्श्वस्थाच्युतहस्ताब्जम् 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 श्रान्ताधात्स्तनयोः शिवम् शान्ताधास्तनयोः शिवम् शान्ताधास्तनयोः शिवम् नृत्यन्ते गायति काचित् पूजन्नोपुरमेखला पार्श्वस्थाच्युतहस्ताब्जम् शान्ताधास्तनयोः शिवम् कोऽप्यो लब्ध्वाच्युतम् कान्तम् गोप्योलब्धाच्युतं कान्तम् गोप्योलब्धाच्युतं कान्तम् श्रिय एकान्तवल्लभम् एकान्तवल्लभम् श्रिय एकान्तवल्लभम् गीतकण्ठ्यः तद्धोर्भ्याम् गीतकण्ठ्यः तद्दोर्भ्याम् गीतकण्ठ्यः तद्दोर्भ्याम् गायन्त्यस्तम् विजह्रिरे गायन्त्यस्तं विजह्रिरे गायन्त्यस्तं विजह्रिरे गोप्योलब्धाच्युतं कान्तम् श्रिय एकान्तवल्लभम् गीतकण्ठ्यः तद्दोर्भ्याम् गायन्त्यस्तं विजह्रिरे वर्णोत्पलालकविटङ्ककपोलघर्मवक्त्रश्रियो वलयनूपुर घोषवाद्यैः कर्णात्पलालकविटलकपोलधर्मवक्त्रश्रियो वलयनोपुरघोषवाद्यैः कर्णात्पलालकविटलकपोलधर्मवस्त्रश्रियो वलयनोपुरघोषवाद्यैः गोप्यः समम् भगवता नृतुस्वकेशसस्रस्रजो भ्रमरगायक रासगोष्ठ्याम् गोप्यसमं भगवता नृतस्वकेशसस्रस्रजो भ्रमरगायकरासगोष्ठ्याम् गोप्यसमं भगवता नृतस्वकेशसस्रजो भ्रमरगायकरासगोष्ठ्याम् कर्णात्पलालकविटङ्ककपोलधर्मवस्त्रश्रियो वलयनोपुरघोषवाद्यैः गोप्यसमं भगवता नृतस्वकेशसस्रजो भ्रमरगायकरासगोष्ठ्याम् एवं परिष्वङ्गकराभिमर्शस्निग्धेक्षणोद्धाम विलासहासैः एवं परिष्वङ्गकराभिमर्शस्निग्धेक्षणोद्धामविलासहासैः एवं परिष्वङ्गकराभिमर्शस्निग्धेक्षणोद्धामविलासहासैः मे मे रमेशो व्रजसुन्दरीभिः प्रेमे रमेशो व्रजसुन्दरीभिः प्रेमे रमेशो व्रजसुन्दरीभिः यथार्भगस्वप्रतिबिम्बविभ्रमः प्रतिबिम्बविभ्रमः यथार्भगस्वप्रतिबिम्बविभ्रमः एवं परिष्वङ्गकराभिमर्शस्निग्धेक्षणोद्धामविलासहासैः प्रेमे रमेशो व्रजसुन्दरीभिः
व्रजसुन्दरीभिः आचार्थकस्वप्रतिबिम्बविभ्रमः तदङ्गसङ्गप्रमुदाकुलेन्द्रियाः तदङ्गसङ्गप्रमुदाकुलेन्द्रियाः तेषानुकूलं कुचपट्टिकां वा तेषानुकूलं कुचपट्टिकां वा आजः प्रतिव्योढुमलं व्रजस्त्रियो नान्यप्रतिव्योढुमलं व्रजस्त्रियो निष्प्रस्तमालाभरणा कुरुद्वः प्रस्तमालाभरणा कुरुद्वः तदङ्गसङ्गप्रमुदाकुलेन्द्रियाः तेषानुकूलं कुचपट्टिकां वा नान्यप्रतिव्योढुमलं व्रजस्त्रियो विस्रस्तमालाभरणा कुरुद्वः विक्रीडितं वीक्ष्य कृष्णविक्रीडितं वीक्ष्य मुमुः खेचरस्त्रियः क्षेचरस्त्रियः कामार्दिता शशाङ्कश्च शशाङ्कश्च सगनो विस्मितो भवत् विस्मितो भवत् कृष्णविक्रीडितं वीक्ष्य मुमुः खेचरस्त्रियः कामार्दिता शशाङ्कश्च सगणो विस्मितो भवत् कृत्वा तावन्तमात्मानम् यावती गोपयोषितः रेमे स भगवान् ताभिः आत्मा रामोऽपि लीलया तासाम् अतिविहारेण प्रान्तानां मदनानि सह रामृजत्करुणः प्रेम्णा सन्तमेनाङ्गपाणिना श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्य